음, शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरूणामधिपस्य पालनीं प्रजासवृत्तिं यमजं तवेदितुं सवर्णिलिङ्गी विदितः द्वैतवने वनेचरः महीभृतां सच्चरितैश्चरैः क्रियाः महीभृतां सच्चरितैश्चरैः क्रियाः महीभृतां सच्चरितैश्चरैः क्रियाः तवेदनिःशेषमशेषितक्रियः सवेदनिःशेषमशेषितक्रियः स सवेदनिःशेषमशेषितक्रियः महोदयैस्तस्य हितानुबन्धिभिः महोदयैस्तस्य हितानुबन्धिभिः महोदयैस्तस्य हितानुबन्धिभिः प्रतीयते धातुरिवेहितं फलैः। प्रतीयते धातुरिवेहितं फलैः प्रतीयते धातुरिवेहितं फलैः 20th శ్లోక పాతటోన్ ననికేని పాతిటోమా? ఓ ఇది ఆ ఓకే ఓకే ఓకే. యా పాతటోన్ మా ఆ, 20th నతే శ్లోక న సజ్యం క్వచిదుద్యతం ధనుః అరే నతే న సజ్యం క్వచిదుద్యతం ధనుః నతే న సజ్యం క్వచిదుద్యతం ధనుః న నతే న సజ్యం క్వచిదుద్యతం ధనుః కృతం న వా కోపవిజింహమాననం కృతం న వా కోపవిజిహ్మమాననం కృతం న వా విజిహ్మమాననం ஹ ம ரெண்டுமே சேர்ந்து வந்தா ஃபர்ஸ்ட் ம வந்து ப்ரொனவுன்ஸ் பண்ணணும். సరే கோப விஜிம்ஹமானனம் कृतं न वा कोपविजिह्ममाननं कृतं न वा कोपविजिह्ममाननं गुणानुरागेण शिरोभिरुह्यते गुणानुरागेण शिरोभिरुह्यते गुणानुरागेण शिरोभिरुह्यते नराधिपैर्माल्यमिवास्य शासनम् नराधिपैर्माल्यमिवास्य शासनं नराधिपैर्माल्यमिवास्य शासनं न तेन सज्यं क्वचित् उद्यतं धनुः कृतं न वा कोपविजिह्मं कोपविजिह्मम् आननं गुणानुरागेण शिरः अभिरुह्यते शिरोभिः शिरोभिः उह्यते उह्यते न धिपैः नराधिपैः माल्यम् इव अस्य शासनम् उह्यते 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 नाम बेरिंग बेरिंग एक्सेप्टिंग और बेरिंग उह्यते कैः उह्यते कैः उह्यते नराधिपैः नराधिपैः उह्यते नराधिपैः कैः उह्यते शिरोभिः नराधिपैः शिरोभिः उह्यते किम् उह्यते किम् उह्यते माल्यं शासनं शासनम् उह्यते कस्य अस्य किमिव किमिव माल्यम् इव केन गुणानुरागेण तर्हि नराधिपैः गुणानुरागेण अस्य शासनं माल्यमिव शिरोभिः उह्यते न कृतं किं न कृतं सज्यं அது வேற ந சஜ்யம் அங்க न सज्यं இங்க வந்து நகிருதம் ஆனனம் நகிருதம் आननं न कृतं किम् आननं किं न कृतम् आननं
कोप कोपविजिह्वं न कृतं न वा कोपविजिम् आननं कोपविजिह्वं कृतं न सज्यं किं न सज्यं क्वचिदुद्यतम्। धनुः न सज्यं ओ धनुः धनुः न उद्यतं न सज्यं उद्यतं धनुः सज्यं न कृतं அப்படியே அங்கேயும் வச்சுக்கிட்டு किं न कृतं सज्यं न कृतं किं सज्यं न कृतं धनुः सज्यं न कृतं कथं भूतम् उद्यतं तेन तथा च तेन क्वचित् धनुः उद्यतं सज्यं न कृतं न वा आननं कोपविजिह्वं कृतं नराधिपैः गुणानुरागेण अस्य शासनं माल्यमिव शिरोभिः उह्यते न तेन न तेन क्वचित् सज्जं धनुः उद्यतं सज्यं न कृतं न तेन क्वचित् उद्यतं सारी धनुः उद्यतं धनुः सज्यं न कृतं धनुः उद्यतं सज्जं न कृतं हम्म। न वा आननं कोपविजिह्वं कृतं आननं कोपविजिह्वं कृतं हम्म। नराधिपैः हम्म। उम्, आ, अधिपैः गुणानुरागेण गुणानुरागेण हम्म। शिरो अस्य சரியா गुणानुरागेण अस्य शासनं गुणानुरा माल्यमिव शिरोभिः उह्यते गुणानुरागेण अस्य शासनं माल्यमिव शिरोभिः उह्यते हम्म। So here he is talking about his mitra sarampat. Mitra means what? Allies. So हम्म, how everyone is allied with him, हम्म, right? क्वचित् धनुः उद्यतं न कृतं. So when will you actually use your bow? ओ, When there is a need to fight. तर्हि तेन नाम दुर्योधनेन धनुः नाम धनुः यदस्ति तत् कदापि उद्यतं सज्यं न कृतम् उद्यतं मीन्स व्हाट ऊर्ध्वकृतं सो टेकिंग अ बो एंड यूजिंग इट एंड हाँ, सज्यम मीन्स एक्चुअली readying it for utility so हम्म, whenever you say it as sajyam what does it mean is when putting the rope of that ओ, particular the guna स्ट्रिंग which we call it as right हम्म, so putting it so न कृतं न सज्यं कदापि न कृतं तेन हम्म, कदापि धनुषः उपयोगः एव न कृतः न वा आननं आननं नाम मुखं मुखं उद्यतं उद्यतं मीन्स व्हाट रेडिंग इट आई मीन रेडी टेकिंग इट ओके क्वचित् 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 एपो क्वचित् नाम यपोर्ध so या whenever I mean there is no occasion where ओकेशन he had to do use his bow न वा को आननं कोपविजिह्वं कृतम् आननं मीन्स मुखं कोपविजिह्वं so when you are having when will you actually be anger when there is some problem when you have a problem and when you are anger then your face will become what you call raudrama then you will have some wrinkles on your forehead and etc that is kopa vijimham kopena vijimham so he never has displayed any kind of restlessness or anger through his facial expressions. So that means never did he had any occasion to actually express his anger. When will anger happen? When there someone creates a problem. So that means that there is no problem that is arising. So there is no one actually revolting. There is no one coming to you for war. So there is no use for there is no occasion for you to actually use your weapons. Why? Because Naradhipaihi, all the other kings, Gunanuragena, Gunaha nama Asya Gunaha. So whatever the traits that Duryodhana is having, and because of the affection that due to his traits, Asya Shasanam. So whatever the आर्डर rule, whatever orders that he gives, everyone is accepting as if it is a garland. Malyam iva. Malyam means what? It is a garland. Malyam iva.
Shirobhihi Uhyate. So whatever his orders, they are like garlands, and everyone will accept the garland with what, with respect and with a lot of what you call acceptance and joy. And Shiro. moreover, it is like a respect, Hmm. honored by Hmm. the orders. Hmm. So that means what, they are accepting his orders with a welcoming, nature. So they are welcoming his orders and they are obeying also. By saying that Shirobhiruhyate, in order to take a garland, you need to bow down. Boredom. So that means what, you are showing your acceptance Us. to the garland. So the Hmm. garland here is the order, and bowing down and accepting is a gesture of acceptance. So no one is actually questioning his authority. Hmm. So everyone is his friends. This can only happen if everyone is your ally. ஆனா லைக் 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 இந்த ஐ டோன்ட் நோ இந்த கேம் ஆஃப் டைஸ்ல லைக் ஹி மேட் தம் கோ டு தி ஃபாரஸ்ட்னா லைக் அந்த கிங்ஸுக்கு தெரிஞ்சிருக்காதா இது like by somehow he defeated them and then sent, oh, every on like in everybody's eyes it will be like a proper way of either okay. like Yeah, I mean, it's in a way of showing that, okay, one is due to the fear of his valor, could be yeah, one, yeah, right? because பெரிய Like, kingdom, like, yeah. okay, going down to, US, the Pakistan Hmm. going down to US, Hmm. Yeah. right? So there is no obedience. Okay. There is no trust. Yeah. It's only because if you don't accept, your existence is at stake. Stick. So therefore you accept, right? அது வேற, இது வந்து you are accepting because of out of joy, out of you want to be a Samanta king of that particular king, Hmm. right? You adore him a lot. Hmm. So with a lot of acceptance and respect that you are accepting, then this is how அங்க இருக்கிற ஆக்சுவல் சுச்சுவேஷன் என்னன்றது அது வந்து Yeah. தெரியாது. Okay. But this is how he actually sees the spy actually sees this, that this is a very great thing, because he is able to have friends with everyone. Everyone is an ally. There is no Hmm. need for him to actually revolt, I mean, to you know to wage a war, or like that. Hmm. Hmm. இது கேம் ஆஃப் டைஸுக்கு சம்ஸ்கிருதம்ல என்ன சொல்லும்? அது என்ன தியூத கிரீடா அப்படின்னு சொல்லுவாங்க. ద్యూత క్రీడ. ம். ద్యూత न अव्ययपदं तेन दकारान्त पुंलिङ्ग तच्छब्दस्य तृतीयाविभक्ति एकवचनान्तं रूपं सज्यम् अकारान्त पुंलिङ्ग सज्ज నపుంసకలింగ. नपुंसकलिङ्ग सज्जशब्दस्य ప్రథమా విభక్తి. प्रथमाविभक्ति एकवचनान्तं रूपं क्वचित् అవ్యయం. अव्यय उद्यतं మ్మ్. अकारान्त नपुंसकलिङ्ग उद्यतशब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं धनुः उकारान्त షకారాంత. ధనుః ధనుషీ षकारान्त ధనూంషి. षकारान्त नपुंसकलिङ्ग धनुःशब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं మ్మ్. कृतं कृतं అదేం నపుంసకలింగం. नपुंसकल अकारान्त नपुंसकलिङ्ग कृतशब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं न वा अव्ययपदं మ్మ్. कोपविजिह्वः కోప अकारान्त విజిహ్వం. ओ विजिह्वं अकारान्त पुंलिङ्ग कोपविजिह्व शब्दस्य మ్మ్. द्वितीयाविभक्ति एकवचनान्तं रूपं మ్మ్. आननम् अकारान्त पुंलिङ्ग आनन शब्दस्य మ్మ్. द्वितीयाविभक्ति एकवचनान्तं रूपं गुणानुरागेण మ్మ్. अकारान्त पुंलिङ्ग गुणानुराग शब्दस्य तृतीयाविभक्ति एकवचनान्तं रूपं మ్మ్. शिरोभिः మ్మ్. సకారాంత నపుంసకలింగం. सकारान्त नपुंसकलिङ्ग शिरस् शब्दस्य तृतीयाविभक्ति बहुवचनान्तं रूपं उह्यते మ్మ్. ఊ- ఊ- ఊహ ఊహ దిస్ ఇస్ సంథింగ్. ఉహ్యతే ఉహ్యతే ఉహ్యంతే. ఐ గెట్ యూ ద ధాతు. ఇట్స్ కర్మణి. आत्मनेपदे ओ కర్మణి. కర్మణి లటి ప్రథమ పురుష ఏకవచనాంతం.
नराधिपैः नराधिपैः अकारान्त पुंलिङ्ग नराधिपशब्दस्य तृतीयाविभक्ति बहुवचनान्तं रूपं माल्यं अकारान्त पुंलिङ्ग माल्य नपुंसकलिङ्ग नपुंसकलिङ्ग माल्य शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं इव न अव्यय प्रथमा विभक्ति येन नराधिपैः दिस् इस् कर्म कर्म सो कर्ता इस् इन् तृतीया सो देयरफॉर इट इज कर्म सो इट विल बी इन् प्रथमा रामेण गम्यते ग्रामः ओके इव अव्ययपदम् अस्य मकारान्त पुंलिङ्ग इदं शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं शासनम् अकारान्त नपुंसकलिङ्ग शासन शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् कोपेन विजिह्मं कोपविजिह्मं तृतीया गुणेषु अनुरागः गुणानुरागः तेन गुणानुरागेण नराणाम् अधिपाः नराधिपाः तस्य तैः नराधिपैः ओके once recite the shloka उह उह वितर्क इति धातोः कर्मणि भवति अस्ति लटि प्रथमपुरुषं ऊह वितर्के वा एवं तन्न स्यात् प्रायः अत्र वोढति इति धातुः स्यात् वोढा वोढ् धातुः स्यात् तस्य कर्मणि ऊह्यते इति स्यात् अस्मादेव धातोः विवाहः इति शब्दः निष्पन्नः भवति वह वह धातुः स्यात् वह धातुः वह धातुः एवं वह वह धातुः एकवारं धातुं पश्यतु एकवारं तस्य कर्मणि ऊह्यते इति भवति वहति इति अथवा तादृश अर्थः भवति अत्र ऊहा इति अस्मिन् अर्थे नास्ति प्रकृते एकवारं श्लोकं पठतु न तेन सज्जं क्वचिदुद्यतं धनुः कृतं न वा कोपविजिह्वमाननं गुणानुरागेण शिरोभिरुह्यते नराधिपैर्माल्यमिवास्य शासनम्